तियोऽध्यायः ध्यानम्। ॐ उद्याद्भानुसहस्रकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरां हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दाश्रियां देवीं बद्धहिमांशुरत्नमुकुटं वन्दे रविन्दस्थिताम्। ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चक्षुरः कोपाद्ययो योद्धुमथाम्बिकां स देवीं शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरेः शृङ्गं तोयवर्षेण तोयदः तस्य चित्वा ततो देवी लीलयैव शरोत्करान् जघान तुरगान् बाणैर्यन्तारं चैव वाजिनां चिच्छेद च धनुः सद्यो ध्वजं चाते समुत्सृतां विव्याध चैव गात्रेषु छिन्नधन्वान् मासुगैः स छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान भुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राहशूलं स कोपादरुणलोचनः चिक्षेप च ततस्तत्तो भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिः रविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतत्शूलं देवी शूलममुञ्चत तत्शूलं शतधातेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगाम गजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिकाद्रुतं हुङ्काराभिहतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैस्तदपि सात्सिनात् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा युध्यमानौ ततस्तौ तु तस्मानागान्महीं गतो युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्कमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरसश्चामरस्य पृथक् कृता उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टिस्थलैश्चैव करालश्च निपातितः देवी क्रुद्धा गलापातैः चूर्णयामास चोद्धतां वाष्कलं भिन्दिपालेन वाणैस्ताम्रं तथान्धकाम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरे वेडालस्यासिनाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्येयमक्षयाम् एवं सङ्खीयमाणे तु स्वसैन्ये महिषासुरः
माहिषेण स्वरूपेण त्रासयामास तान् गणान् काश्चित्तुण्डप्रहारेण क्षुरक्षेपैस्तथा परान् लाङ्गूलताडिताश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन काश्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकमभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः क्षुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चाश्चिक्षेप च ननाद च वेगभ्रमणविक्षुण्ण महीतस्य व्यशीर्यत लाङ्गूलेनाहतश्चाब्दिः प्लावयामास सर्वतः दूतशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्घनाः श्वासानिलास्तः शतशो निपेतुर्नभसोचलाः इति क्रोधसमाद्मात मापतन्तं महासुरा दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् सा क्षिप्त्वा तस्य वै पाशं तं ववन्द महासुरं तत्याज माहिषं रूपं सोऽपि बद्धो महामृधे ततः सिंहोऽभवत् सद्यो यावत्तस्याम्बिका शिरः छिन्नत्ति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवाशु पुरुषा देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तं चकर्ष जगर्ज च करस्तस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमं पपौ पुनः पुनश्चैव जहासारुणलोचना ननर्द चासुरः सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहितास्तेन चूर्णयन्ति सरोत्करैः उवाच तं मदोद्धूत मुखरागाकुलाक्षरां देव्युवाच गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहं मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः ऋषिरुवाच एवमुक्त्वा समोत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडया ततः सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं न नाशतात् प्रहर्षं च परं जग्मुः सकला देवतागणाः तुष्टुवुस्तां सुरा देवी सह दिव्यैर्महर्षिभिः
जगुर्गन्धर्वपतयो नन्दृतुश्चाप्सरो गणाः। ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुर सायुज्य प्राप्ति नाम तृतीयोत्सवः। श्रीदेव्यार्पणमस्तु।